देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं तद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। अन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैपीडितानां भक्तानाम् अभयप्रदं कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं तद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। अन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैपीडितानां भक्तानाम् अभयप्रदं कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं तद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। अन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैपीडितानां भक्तानाम् अभयप्रदं कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं तद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। अन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूर
क्रूरग्रहैर्पीडितानां भक्तानाम् अभयप्रदं कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं तद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ती भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहैर्पीडितानां भक्तानाम् अभयप्रदं कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं तद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ती भयदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहैर्पीडितानां भक्तानाम् अभयप्रदं कोटिसूर्यप्रतीकाशमभिचारिकनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तवेद्यं यज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचकसंज्ञकम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात्।